श्री सूक्तम् ॐ हिरण्यवर्णां हरिणीं ॐ हिरण्यवर्णां हरिणीं सुवर्णरजतस्रजां सुवर्णरजतस्रजां ॐ हिरण्यवर्णां हरिणीं सुवर्णरजतस्रजां चन्द्रां हिरण्मयीं चन्द्रां हिरण्मयीं लक्ष्मीं लक्ष्मीं जातवेदोम आवह जातवेदोम आवह चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदोम आवह ताम आवह ताम आवह जातवेदो जातवेदो लक्ष्मी मनपगामिनी लक्ष्मी मनपगामिनी ताम आवह जातवेदो लक्ष्मी मनपगामिनी यस्यां हिरण्यं विन्देयं विन्देयं कामश्वं कामश्वं पुरुषानहं पुरुषानहं यस्यां हिरण्यं विन्देयं कामश्वं पुरुषानहम् अश्वपूर्वां अश्वपूर्वां रथमध्यां रथमध्यां हस्तिनाद हस्तिनाद प्रबोधिनीं प्रबोधिनीं अश्वपूर्वां रथमध्यां हस्तिनाद प्रबोधिनीं श्रियं देवीमुपह्वये श्रियं देवीमुपह्वये श्रीर्मादेवेर्जुषतां श्रीर्मादेवेर्जुषतां श्रियं देवीमुपह्वये श्रीर्मादेवेर्जुषतां कां सोऽस्मितां कां सोऽस्मितां हिरण्यप्राकार हिरण्यप्राकार मार्द्रां मार्द्रां ज्वलन्तीं ज्वलन्तीं तृप्तां तर्पयन्तीं तृप्तां तर्पयन्तीं कां सोऽस्मितां हिरण्यप्राकारा मार्द्रां ज्वलन्तीं तृप्तां तर्पयन्तीं पद्मे स्थितां पद्मे स्थितां पद्मवर्णां पद्मवर्णां तामिहोपह्वये श्रियम् तामिहोपह्वये श्रियम् पद्मे स्थितां पद्मवर्णां तामिहोपह्वये श्रियम् चन्द्रां प्रभासां चन्द्रां प्रभासां यशसा ज्वलन्तीं
यशसा ज्वलन्तीं श्रियं लोके श्रियं लोके देवजुष्टामुदारां देवजुष्टामुदारां चन्द्रां प्रभासां यशसा ज्वलन्तीं श्रियं लोके देवजुष्टामुदारां तां पद्मिनीमीं तां पद्मिनीमीं शरणमहं शरणमहं प्रपद्ये प्रपद्ये लक्ष्मीर्मे लक्ष्मीर्मे नश्यतां त्वां वृणे नश्यतां त्वां वृणे तां पद्मिनीमीं शरणमहं प्रपद्ये लक्ष्मीर्मे नश्यतां त्वां वृणे आदित्यवर्णे आदित्यवर्णे तपसोधिजातो तपसोधिजातो वनस्पतिस्तव वनस्पतिस्तव वृक्षोत बिल्वः वृक्षोत बिल्वः आदित्यवर्णे तपसोधिजातो वनस्पतिस्तव वृक्षोत बिल्वः तस्य फलानि तस्य फलानि तपसानुदत्तु तपसानुदन्तु मायान्तरायाश्च मायान्तरायाश्च बाह्या अलक्ष्मीः बाह्या अलक्ष्मीः तस्य फलानि तपसानुदन्तु मायान्तरायाश्च बाह्या अलक्ष्मीः उपैतु माम् उपैतु माम् देवसख देवसख कीर्तिश्च मणिना सह कीर्तिश्च मणिना सह उपैतु माम् देवसख कीर्तिश्च मणिना सह प्रादुर्भूतोऽस्मि प्रादुर्भूतोऽस्मि राष्ट्रेऽस्मिन् राष्ट्रेऽस्मिन् कीर्तिमृद्धिम् कीर्तिमृद्धिम् ददातु मे ददातु मे प्रादुर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिमृद्धिम् ददातु मे क्षुत्पिपासामला क्षुत्पिपासामला ज्येष्ठामलक्ष्मी ज्येष्ठामलक्ष्मी नाशयाम्यहम् नाशयाम्यहम् क्षुत्पिपासामलां ज्येष्ठामलक्ष्मीं नाशयाम्यहम् अभूतिमसमृद्धिं च अभूतिमसमृद्धिं च सर्वां सर्वां निर्णुद मे गृहात् निर्णुद मे गृहात् अभूतिमसमृद्धिं च सर्वां निर्णुद मे गृहात् गन्धद्वारां दुरा
गन्धद्वारां दुराधर्षां नित्यपुष्टां करेषिणीं नित्यपुष्टां करेषिणीं गन्धद्वारां दुराधर्षां नित्यपुष्टां करेषिणीं ईश्वरीगुं सर्वभूतानां तामिहोपह्वये श्रियम् ईश्वरीगुं सर्वभूतानां तामिहोपह्वये श्रियम् मनसः काममाकूतिम् वाचः सत्यमशीमहि मनसः काममाकूतिम् वाचः सत्यमशीमहि पशूनां रूपमन्नस्य मयि श्री श्रेयताम् यशः पशूनां रूपमन्नस्य मयि श्री श्रेयताम् यशः कर्दमेन प्रजाभूता मयि संभव कर्दमा श्रियं वासय मे कुले मातरं पद्ममालिनीं श्रियं वासय मे कुले मातरं पद्ममालिनीं आपः सृजन्तु स्निग्धानि चिक्लीत वस मे गृहे आपसृजन्तु स्निग्धानि चिक्लीत वस मे गृहे निच देवे मातरं श्रियं वासय मे कुले निच देवे मातरं श्रियं वासय मे कुले आर्द्रां पुष्करिणीं पुष्टिं पिङ्गलां पद्ममालिनीं आर्द्रां पुष्करिणीं पुष्टिं पिङ्गलां पद्ममालिनीं चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो म आवह आर्द्रां यः करिणीं
यष्टिं सुवर्णां हेममालिनीं आर्द्रां यः करिणीं यष्टिं सुवर्णां हेममालिनीं सूर्यां हिरण्मयीं सूर्यां हिरण्मयीं लक्ष्मीं जातवेदोम आवह लक्ष्मीं जातवेदोम आवह सूर्यां हिरण्मयीं लक्ष्मीं जातवेदोम आवह ताम आवह जातवेदो ताम आवह जातवेदो लक्ष्मी मनपगामिनी ताम आवह जातवेदो लक्ष्मी मनपगामिनी यस्याम हिरण्यम यस्याम हिरण्यम प्रभूतं गावो प्रभूतं गावो दास्यो स्वान विन्देयं पुरुषानहं यस्यां हिरण्यं प्रभूतं गावो दास्यो स्वान विन्देयं पुरुषानहं सर्वमंगलमांगल्ये शिवे सर्वार्थसाधिके सर्वमंगलमांगल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यंबके देवी नारायणि नमोस्तुते नारायणि नमोस्तुते नारायणि नमोस्तुते ओम महादेव्यै च विद्महे ओम महादेव्यै च विद्महे विष्णुपत्नी च धीमहि तन्नो लक्ष्मी प्रचोदयात् तन्नो लक्ष्मी प्रचोदयात् हिरण्यवर्णां हरिणीं सुवर्णरजतस्रजां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदोम आवह ताम आवह जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं विन्देयं गामश्वं पुरुषानहं अश्वपूर्वां प्रथमध्यां हस्तिनादप्रबोधिनीं श्रियं देवीमुपह्वये श्रीर्माद्देवेर्जुषतां कां सोऽस्मितां हिरण्यप्राकारमार्द्रां ज्वलन्तीं तृप्तां तर्पयन्तीं पद्मे स्थितां पद्मवर्णां तामिहोपह्वये श्रियं चन्द्रां प्रभासां यशसा ज्वलन्तीं श्रियं लोके देवजुष्ठामुदाराम् तां पद्मिनीं शरणमहं प्रपद्ये लक्ष्मीर्मे नश्यतां त्वां वृणे
आदित्यवर्णे तपसोधिजातो वनस्पतिस्तव वृक्षोथ बिल्वः तस्य फलानि तपसानुदन्तु मायान्तरायाश्च बाह्या अलक्ष्मीः उपैतु मां देवसकीर्तिश्च मणिना सह प्रादुर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिवृद्धिं ददातु मे क्षुत्पिपासामलां ज्येष्ठामलक्ष्मीं नाशयाम्यहम् अभूतिमसमृद्धिं च सर्वान्निर्णुद मे गृहात् गन्धद्वारां दुराधर्षां नित्यपुष्टां करेषिणीम् ईश्वरीगुं सर्वभूतानां तामिहोपह्वये श्रियम् मनसत्काममाकूतिं वाच सत्यमशीमहे पशूनां रूपमन्नस्य मयि श्रीश्रयतां यशः कर्दमेन प्रजा भूतां मयि सम्भव कर्दम श्रियं वासय मे कुले मातरं पद्ममालिनीम् आपसृजन्तु स्निग्धानि चिक्लीतवस मे गृहे निज जेवे मातरं श्रियं वासय मे कुले आर्द्रां पुष्करिणीं पुष्टिं पिङ्गलां पद्ममालिनी चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदोम आवह आर्द्रां यः करिणीं यष्टिं सुवर्णां हेममालिनीं सूर्यां हिरण्मयीं लक्ष्मीं जातवेदोम आवह ताम आवह जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं प्रभूतं गावो दास्यो स्वान् विन्देयं पुरुषानहम् सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके देवि नारायणि नमोऽस्तु ते नारायणि नमोऽस्तु ते नारायणि नमोऽस्तु ते ॐ महादेव्यै च विद्महे विष्णुपत्नी च धीमहि तन्नो लक्ष्मी प्रचोदयात् ॐ शान्ति शान्ति शान्तिः।